ஸ்ரீமத்பாகவத மகாபுராணம் இரண்டாவது ஸ்கந்தம் அத்தியாயம் 8. ஸ்ரீமத் பாகவத மகாபுராணம் செகண்ட் ஸ்கந்தா சாப்டர் 8. பரீட்சித்தின் கேள்விகள். ராஜோவாச்ச பிரம்மணா சோதிதோ பிரம்மன் குணாக்யானே குணஸ்ய ச யஸ்மை யஸ்மை யதா பிராஹ நாரதோ தேவதர்ஷணः ஏதத்வேதிதுமிச்சாமி தத்வம் வேதவிதாம் வர ஹரேரத்புதவீர்யஸ்ய கதாலோகः சுமங்கலாः கதயஸ்வ மகாபாக யதாஹம் அகிலாத்மனி கிருஷ்ணே நிவேஷ்ய நிஸ்ஸங்கம் மனஸ்த்யக்ஷ்யே களேவரம் शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावः सरोरुहं दुनोति शमलं कृष्णः सलिलस्य यथा शरत् धौतात्मा पुरुषः कृष्ण पादमूलं न मुञ्चति मुक्तसर्वपरिक्लेश पान्तस्वशरणं यथा यदधातुमथो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद्यदुदरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुष इयत्तावयवै पृथक् तावानसाविति प्रोक्तः संस्थावयवानिव अज सृजति भूतानि भूतात्मा यदनुग्रहात् ददृशे येन तद्रूपं नाभिपद्मसमुद्भवः स चापि यत्र पुरुषो विश्वस्थित्युद्भवाप्ययः मुक्त्वात्ममायां मायेश शेते सर्वगुहाशयः पुरुषावयवैर्लोका सपाला पूर्वकल्पिताः लोकैरमुष्यावयवा सपालैरिति सुश्रुमा यावान् कल्पो विकल्पो वा यथा कालोऽनुमीयते भूतभव्यभवः शब्द आयुर्मानं च यत्सतः कालस्यानुगतिर्यातु लक्ष्यतेऽन्विबृहत्यपि यावत्यकर्म गतयो यादृशी द्विजसत्तमा यस्मिन् कर्म समावायो यथा येनोपगृह्यते गुणानां गुणिनां चैव परिणामम् अभीप्सतां भूपातालकगुप्व्योम ग्रहनक्षत्रभूभृतां सरित्समुद्रद्वीपानां सम्भवश्चैतदोकसां प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेददः महतां चानुचरितं वर्णाश्रमविनिश्चयः युगानि युगमानं च धर्मो यश्च युगे युगे अवतारानुचरितं यदाश्चर्यतमं हरेः नृणां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मकृच्छ्रेषु जीवतां तत्त्वानां परिसङ्ख्यानां लक्षणं हेतुलक्षणं पुरुषाराधनविधिर्योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिर्लिङ्गभङ्गस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासः पुराणयोः सम्प्लवः सर्वभूतानां विक्रमप्रतिसङ्ग्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः यश्चानुशायिनां सर्गः। पाखण्डस्य च सम्भवः। आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः। यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य वा यथा मायाम् उदास्ते साक्षिवद्विभुः। सर्वमेतच्च भगवान् पृच्छते मेऽनुपूर्वशः। तत्त्वतोऽर्हस्युदाहर्तुं प्रपन्नाय महामुने। अत्र प्रमाणं हि भवान् परमेष्ठी यथात्मभूः। परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैकृतं। न मे सवपरायन्ति ब्रह्मन् न च नाधमी। पिबदोच्युत पीयूषम् अन्यत्र कुपिता द्विजात्। सूत उवाच स उपामन्त्रितो राज्ञा कथायामिति सत्पतेः। ब्रह्मरातो भृशं प्रीतो विष्णुरातेन संसदि। प्राह भागवतं नाम पुराणं ब्रह्म संमितं। ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते। यद् यत् परीक्षिदृषभः पाण्डूनामनुपृच्छति। आनुपूर्व्येण तत्सर्वम् आख्यातुम् उपचक्रमे. ஸ்ரீமத் மகாபுராணம் இரண்டாவது ஸ்கந்தத்தில் எட்டாவது அத்தியாயம் சம்பூர்ணம். கோபிகா ஜீவனஸ்மரணம். கோவிந்தா கோவிந்தா நாராயணா அகில குரு பகவன் நமஸ்தே.